यस्मादिदं जगदुदेति चतुर्मुखाद्यं यस्मिन्नवस्थितमशेषमशेषमूले यत्रोपयाति विलयं च समस्तमन्ते दृग्गोचरो भवतु मेऽद्य दीनबन्धुः। चक्रं सहस्रकरचारुकरारविन्दे गुर्वी गदाधरवरश्च विभाति यस्य पक्षीन्द्रपृष्ठपरिरोपितपादपद्मो दृग्गोचरो भवतु मेऽद्य दीनबन्धुः। येनोद्धृता वसुमती सलिले निमग्ना नग्ना च पाण्डववधूः स्थगितादुकूलैः सम्मोचितो जलचरस्य मुखाङ्गजेन्द्रो दृग्गोचरो भवतु मेऽद्य दीनबन्धुः। यस्यार्धदृष्टिवशतस्तु सुराः समृद्धिं कोपेक्षणेन दनुजा विलयं व्रजन्ति भीताश्चरन्ति च यतोऽर्कयमानिलाद्याः दृग्गोचरो भवतु मेऽद्य दीनबन्धुः। गायन्ति सामकुशलायमयं मखेषु ध्यायन्ति धीरमतयो यतयो विविक्ते पश्यन्ति योगिपुरुषाः पुरुषं शरीरे दृग्गोचरो भवतु मेऽद्य दीनबन्धुः। आकाररूपगुणयोगविवर्जितोऽपि भक्तानुकम्पनिमित्तगृहीतमूर्तिः यः सर्वगोऽपि कृतशेषशरीरशय्यो दृग्गोचरो भवतु मेऽद्य दीनबन्धुः। यस्याङ्घ्रिपङ्कजमुनिद्रमुनीन्द्रवृन्दैराराध्यते भवदवानलदाः शान्त्यै सर्वापराधमविचिन्त्य ममाखिलात्मा दृग्गोचरो भवतु मेऽद्य दीनबन्धुः। यन्नामकीर्तनपरः स्वपचोऽपि मानं हित्वाखिलं कलिमलं भुवनं पुनाति दग्ध्वा ममाघमखिलं करुणेक्षणेन दृग्गोचरो भवतु मेऽद्य दीनबन्धुः। दीनबन्ध्वष्टकं पुण्यं ब्रह्मानन्देन भाषितं यः पठेत् प्रयतो नित्यं तस्य विष्णुः प्रसीदति। यस्मादिदं जगदुदेति चतुर्मुखाद्यं यस्मिन्नवस्थितमशेषमशेषमूले यत्रोपयाति विलयं च समस्तमन्ते दृग्गोचरो भवतु मेऽद्य दीनबन्धुः। चक्रं सहस्रकरचारुकरारविन्दे गुर्वी गदाधरवरश्च विभाति यस्य पक्षीन्द्रपृष्ठपरिरोपितपादपद्मो दृग्गोचरो भवतु मेऽद्य दीनबन्धुः। येनोद्धृता वसुमती सलिले निमग्ना नग्ना च पाण्डववधूः स्थगितादुकूलैः सम्मोचितो जलचरस्य मुखाङ्गजेन्द्रो दृग्गोचरो भवतु मेऽद्य दीनबन्धुः। यस्यार्धदृष्टिवशतस्तु सुराः समृद्धिं कोपेक्षणेन दनुजा विलयं व्रजन्ति भीताश्चरन्ति च यतोऽर्कयमानिलाद्याः दृग्गोचरो भवतु मेऽद्य दीनबन्धुः।
गायन्ति सामकुशलायमयं मखेषु ध्यायन्ति धीरमतयो यतयो विविक्ते पश्यन्ति योगिपुरुषाः पुरुषं शरीरे दृग्गोचरो भवतु मेऽद्यसदीनबन्धुः आकाररूपगुणयोगविवर्जितोऽपि भक्तानुकम्पनिमित्तगृहीतमूर्तिः यः सर्वगोऽपि कृतशेषशरीरशय्यो दृग्गोचरो भवतु मेऽद्यसदीनबन्धुः यस्याङ्घ्रिपङ्कजमुनिन्द्रमुनीन्द्रवृन्दैराराध्यते भवदवानलदाः शान्त्यै सर्वापराधमविचिन्त्य ममाखिलात्मा दृग्गोचरो भवतु मेऽद्यसदीनबन्धुः यन्नामकीर्तनपरः स्वपचोऽपि मानं हित्वाखिलं कलिमलं भुवनं पुनाति दग्ध्वा ममाघमखिलं करुणेक्षणेन दृग्गोचरो भवतु मेऽद्यसदीनबन्धुः दीनबन्ध्वष्टकं पुण्यं ब्रह्मानन्देन भाषितं यः पठेत् प्रयतो नित्यं तस्य विष्णुः प्रसीदति। यस्मादिदं जगदुदेति चतुर्मुखाद्यं यस्मिन्नवस्थितमशेषमशेषमूले यत्रोपयाति विलयं च समस्तमन्ते दृग्गोचरो भवतु मेऽद्यसदीनबन्धुः चक्रं सहस्रकरचारुकरारविन्दे गुर्वी गदाधरवरश्च विभाति यस्य पक्षीन्द्रपृष्ठपरिरोपितपादपद्मो दृग्गोचरो भवतु मेऽद्यसदीनबन्धुः येनोद्धृता वसुमती सलिले निमग्ना नग्ना च पाण्डववधूः स्थगितादुकूलैः सम्मोचितो जलचरस्य मुखाङ्गजेन्द्रो दृग्गोचरो भवतु मेऽद्यसदीनबन्धुः यस्यार्धदृष्टिवशतस्तु सुराः समृद्धिं कोपेक्षणेन दनुजा विलयं व्रजन्ति भीताश्चरन्ति च यतोऽर्कयमानिलाद्याः दृग्गोचरो भवतु मेऽद्यसदीनबन्धुः गायन्ति सामकुशलायमयं मखेषु ध्यायन्ति धीरमतयो यतयो विविक्ते पश्यन्ति योगिपुरुषाः पुरुषं शरीरे दृग्गोचरो भवतु मेऽद्यसदीनबन्धुः आकाररूपगुणयोगविवर्जितोऽपि भक्तानुकम्पनिमित्तगृहीतमूर्तिः यः सर्वगोऽपि कृतशेषशरीरशय्यो दृग्गोचरो भवतु मेऽद्यसदीनबन्धुः यस्याङ्घ्रिपङ्कजमुनिन्द्रमुनीन्द्रवृन्दैराराध्यते भवदवानलदाः शान्त्यै सर्वापराधमविचिन्त्य ममाखिलात्मा दृग्गोचरो भवतु मेऽद्यसदीनबन्धुः यन्नामकीर्तनपरः स्वपचोऽपि मानं हित्वाखिलं कलिमलं भुवनं पुनाति दग्ध्वा ममाघमखिलं करुणेक्षणेन दृग्गोचरो भवतु मेऽद्यसदीनबन्धुः दीनबन्ध्वष्टकं पुण्यं
ब्रह्मानन्देन भाषितम् यः पठेत् प्रयतो नित्यं तस्य विष्णुः प्रसीदति। यस्मादिदं जगदुदेति चतुर्मुखाद्यं यस्मिन्नवस्थितमशेषमशेषमूले यत्रोपयाति विलयं च समस्तमन्ते दृग्गोचरो भवतु मेऽद्य दीनबन्धुः। चक्रं सहस्रकरचारुकरारविन्दे गुर्वी गदाधरवरश्च विभाति यस्य पक्षीन्द्रपृष्ठपरिरोपितपादपद्मो दृग्गोचरो भवतु मेऽद्य दीनबन्धुः। येनोद्धृता वसुमती सलिले निमग्ना नग्ना च पाण्डववधूः स्थगितादुकूलैः सम्मोचितो जलचरस्य मुखाङ्गजेन्द्रो दृग्गोचरो भवतु मेऽद्य दीनबन्धुः। यस्यार्धदृष्टिवशतस्तु सुराः समृद्धिं कोपेक्षणेन दनुजा विलयं व्रजन्ति भीताश्चरन्ति च यतोऽर्कयमानिलाद्याः दृग्गोचरो भवतु मेऽद्य दीनबन्धुः। गायन्ति सामकुशलायमयं मखेषु ध्यायन्ति धीरमतयो यतयो विविक्ते पश्यन्ति योगिपुरुषाः पुरुषं शरीरे दृग्गोचरो भवतु मेऽद्य दीनबन्धुः। आकाररूपगुणयोगविवर्जितोऽपि भक्तानुकम्पनिमित्तगृहीतमूर्तिः यः सर्वगोऽपि कृतशेषशरीरशय्यो दृग्गोचरो भवतु मेऽद्य दीनबन्धुः। यस्याङ्घ्रिपङ्कजमुनिद्रमुनीन्द्रवृन्दैराराध्यते भवदवानलदाः शान्त्यै सर्वापराधमविचिन्त्य ममाखिलात्मा दृग्गोचरो भवतु मेऽद्य दीनबन्धुः। यन्नामकीर्तनपरः स्वपचोऽपि मानं हित्वाखिलं कलिमलं भुवनं पुनाति दग्ध्वा ममाघमखिलं करुणेक्षणेन दृग्गोचरो भवतु मेऽद्य दीनबन्धुः। दीनबन्ध्वष्टकं पुण्यं ब्रह्मानन्देन भाषितं यः पठेत् प्रयतो नित्यं तस्य विष्णुः प्रसीदति। यस्मादिदं जगदुदेति चतुर्मुखाद्यं यस्मिन्नवस्थितमशेषमशेषमूले यत्रोपयाति विलयं च समस्तमन्ते दृग्गोचरो भवतु मेऽद्य दीनबन्धुः। चक्रं सहस्रकरचारुकरारविन्दे गुर्वी गदाधरवरश्च विभाति यस्य पक्षीन्द्रपृष्ठपरिरोपितपादपद्मो दृग्गोचरो भवतु मेऽद्य दीनबन्धुः। येनोद्धृता वसुमती सलिले निमग्ना नग्ना च पाण्डववधूः स्थगितादुकूलैः सम्मोचितो जलचरस्य मुखाङ्गजेन्द्रो दृग्गोचरो भवतु मेऽद्य दीनबन्धुः। यस्यार्धदृष्टिवशतस्तु सुराः समृद्धिं
कोपेक्षणेन दनुजा विलयं व्रजन्ति भीताश्चरन्ति च यतोऽर्कयमानिलाद्याः दृग्गोचरो भवतु मेऽद्य स दीनबन्धुः गायन्ति सामकुशलायमयं मखेषु ध्यायन्ति धीरमतयो यतयो विविक्ते पश्यन्ति योगिपुरुषाः पुरुषं शरीरे दृग्गोचरो भवतु मेऽद्य स दीनबन्धुः आकाररूपगुणयोगविवर्जितोऽपि भक्तानुकम्पनिमित्तगृहीतमूर्तिः यः सर्वगोऽपि कृतशेषशरीरशय्यो दृग्गोचरो भवतु मेऽद्य स दीनबन्धुः यस्याङ्घ्रिपङ्कजमुनिद्रमुनीन्द्रवृन्दैराराध्यते भवदवानलदाः शान्त्यै सर्वापराधमविचिन्त्य ममाखिलात्मा दृग्गोचरो भवतु मेऽद्य स दीनबन्धुः यन्नामकीर्तनपरः स्वपचोऽपि मानं हित्वाखिलं कलिमलं भुवनं पुनाति दग्ध्वा ममाघमखिलं करुणेक्षणेन दृग्गोचरो भवतु मेऽद्य स दीनबन्धुः दीनबन्ध्वष्टकं पुण्यं ब्रह्मानन्देन भाषितं यः पठेत् प्रयतो नित्यं तस्य विष्णुः प्रसीदति यस्मादिदं जगदुदेति चतुर्मुखाद्यं यस्मिन्नवस्थितमशेषमशेषमूले यत्रोपयाति विलयं च समस्तमन्ते दृग्गोचरो भवतु मेऽद्य स दीनबन्धुः चक्रं सहस्रकरचारुकरारविन्दे गुर्वी गदाधरवरश्च विभाति यस्य पक्षीन्द्रपृष्ठपरिरोपितपादपद्मो दृग्गोचरो भवतु मेऽद्य स दीनबन्धुः येनोद्धृता वसुमती सलिले निमग्ना नग्ना च पाण्डववधूः स्थगितादुकूलैः सम्मोचितो जलचरस्य मुखाङ्गजेन्द्रो दृग्गोचरो भवतु मेऽद्य स दीनबन्धुः यस्यार्धदृष्टिवशतस्तु सुराः समृद्धिं कोपेक्षणेन दनुजा विलयं व्रजन्ति भीताश्चरन्ति च यतोऽर्कयमानिलाद्याः दृग्गोचरो भवतु मेऽद्य स दीनबन्धुः गायन्ति सामकुशलायमयं मखेषु ध्यायन्ति धीरमतयो यतयो विविक्ते पश्यन्ति योगिपुरुषाः पुरुषं शरीरे दृग्गोचरो भवतु मेऽद्य स दीनबन्धुः आकाररूपगुणयोगविवर्जितोऽपि भक्तानुकम्पनिमित्तगृहीतमूर्तिः यः सर्वगोऽपि कृतशेषशरीरशय्यो दृग्गोचरो भवतु मेऽद्य स दीनबन्धुः यस्याङ्घ्रिपङ्कजमुनिद्रमुनीन्द्रवृन्दैराराध्यते भवदवानलदाः शान्त्यै सर्वापराधमविचिन्त्य ममाखिलात्मा दृग्गोचरो भवतु मेऽद्य स दीनबन्धुः यन्नामकीर्तनपरः स्वपचोऽपि मानं
हित्वाखिलं कलिमलं भुवनं पुनाति दग्ध्वा ममाघमखिलं करुणे क्षणेन दृग्गोचरो भवतु मेद्यस दीनबन्धुः दीनबन्ध्वष्टकं पुण्यं ब्रह्मानन्देन भाषितम् यः पठेत् प्रयतो नित्यं तस्य विष्णुः प्रसीदति इति श्री परमहंसस्वामी ब्रह्मानंद विरचितं दीनबन्ध्वष्टकं सम्पूर्णम्।